श्री गुरुभ्यो नमः। सद्धोजातमपद्यामि सद्धोजाताय नमो नमः। भवे भवे नादि भवे भवस्वाम उद्वाय नमः। ओम आमदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमः। रुद्राय नमो कालाय नमः। कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमुताय नमः। सर्वभूतधमनाय नमो मन्मनाय नमः। ओम श्रीं अघोरेभ्यो तुघोरेभ्यो घोरघोरतरेभ्यः ओम सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपभ्यः। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशान सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्मस्वाम्य अस्तु सदाशिवम् इति पंचब्रह्ममन्त्रेण शुद्धोदकेन स्नापयामि। हरः ॐ आपो इष्टामयो भुवस्ताम् ऊर्जे तथा तमो मञ्जीरणाय तत्सते रोषीवतमो रतस्तस्य पाठ्येतीतनः उद्दीपमातरः तस्मात् आपो जनयता जनः। श्री गुरु महागणपतिये नमः। फलपञ्चामृत स्नानानन्तरं शुद्धोदकेन स्नापयामि।